जीवोद्धराथावतारम् कलाकाङ्कतेजोधिकामोदिवक्त्रम् खलानीशवादापनोदार्हदीक्षम् खलानीशवादापनोदार्हदीक्षम् समाधिस्थमूर्तिम् समाधिस्थमूर्तिम् भजे ज्ञानदेवम् समाधिस्थमूर्तिम् भजे ज्ञानदेवम् सिंहासनस्थम् पदाम्भोजतेजः स्फुरदिक्प्रदेशम् विधीन्द्रादिदेवैः सदा स्तूयमानम् विधीन्द्रादिदेवैः सदा स्तूयमानम् समाधिस्थमूर्तिम् समाधिस्थमूर्तिम् भजे ज्ञानदेवम् समाधिस्थमूर्तिम् भजे ज्ञानदेवम् समाधिस्थमूर्तिम् भजे ज्ञानदेवम् गदा शङ्खचक्रादिभिर्भावितांगम् चिदानन्दसंलक्ष्य नाट्यस्वरूपम् यमाद्यष्टभेदाङ्गयोगप्रवीणम् यमाद्यष्टभेदाङ्गयोगप्रवीणम् समाधिस्थमूर्तिम् समाधिस्थमूर्तिम् भजे ज्ञानदेवम् समाधिस्थमूर्तिम् भजे ज्ञानदेवम् लुलायस्य वक्त्राच्युतिम् पाठयन्तम् प्रतिष्ठानपुर्यान् सुधी सङ्गसेव्यम् चतुर्वेदतन्त्रेतिहासादिपूर्णम् चतुर्वेदतन्त्रेतिहासादिपूर्णम् समाधिस्थमूर्तिम् समाधिस्थमूर्तिम् भजे ज्ञानदेवम् समाधिस्थमूर्तिम् भजे ज्ञानदेवम् समाधिस्थमूर्तिम् भजे ज्ञानदेवम् सदा पंढरीनाथ पादाब्जभृङ्गम् निवृत्तेश्वरानुग्रहात् प्राप्ततत्त्वम् महेन्द्रायणी तीरभूमौ वसन्तम् महेन्द्रायणी
समाधिस्थमूर्तिम् समाधिस्थमूर्तिम् भजे ज्ञानदेवम् समाधिस्थमूर्तिम् भजे ज्ञानदेवम् रणे कृष्ण बीभत्सु संवाद भूतो रुगीतार्थ बोधाय ज्ञानेश्वरी वै कृतिर्निर्मितायेन च प्राकृतोक्त्या कृतिर्निर्मितायेन च प्राकृतोक्त्या समाधिस्थमूर्तिम् समाधिस्थमूर्तिम् भजे ज्ञानदेवम् समाधिस्थमूर्तिम् भजे ज्ञानदेवम् समाधिस्थमूर्तिम् भजे ज्ञानदेवम् चिराभ्यास संयोग सिद्धेर्बलाढ्यो बृहद्व्याघ्रशायी महाञ्चाङ्गदेवः निरीक्ष्याग्रकुड्यागतं वीतगर्वः निरीक्ष्याग्रकुड्यागतं वीतगर्वः समाधिस्थमूर्तिम् समाधिस्थमूर्तिम् भजे ज्ञानदेवम् समाधिस्थमूर्तिम् भजे ज्ञानदेवम् क्वचित् तीर्थयात्रामिषेणेति नीत्वा स्वसंवेद्य तत्त्वं न जानासि विष्णोः ततः प्रेषितः खेचरं नाम देवः ततः प्रेषितः खेचरं नाम देव समाधिस्थमूर्तिम् समाधिस्थमूर्तिम् भजे ज्ञानदेवम् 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 समाधिस्थमूर्तिम् भजे ज्ञानदेवम्। Mm-hmm.
कलाङ्काङ्कतेजोऽधिकामोऽधिवक्त्रम् खलानीशवादापनोदार्हदीक्षम् खलानीशवादापनोदार्हदीक्षम् समाधिस्थमूर्तिम् समाधिस्थमूर्तिम् भजे ज्ञानदेवम् समाधिस्थमूर्तिम् भजे ज्ञानदेवम्